श्रीदेव्यथर्वशीर्षम् ॐ सर्वे वै देवा देवीमुपतस्थुः कासित्वं महादेवीते सा ब्रवीत् अहं ब्रह्मस्वरूपिणी मत्तः प्रकृतिपुरुषात्मकं जगता शून्यं च शून्यं च अहमानन्दानानन्दौ अहं विज्ञानाविज्ञाने अहं ब्रह्मा ब्रह्मणि वेदितव्ये अहं पञ्चभूतान्यपञ्चभूतानि अहमखिलं जगता वेदोऽहमवेदोऽहम् विद्याहमविद्याहम् अजाहमनजाहम् अधश्चोर्ध्वं च त्र्यक्यचाहम् अहं रुद्रेभिर्वसुभिश्चरामि अहमादित्यैरुतविश्वदेवैः अहं मित्रावरुणा उभौ बिभर्मि अहमिन्द्राग्नी अहमश्विना उभौ अहं सोमं त्वष्टारं पूषणं भगं दधामि अहं विष्णुमुरुक्रमं ब्रह्माणमुत प्रजापतिं दधामि अहं दधामि द्रविणं हविष्मतेषु प्राप्ये यजमानाय सुन्वते अहं राष्ट्रे संगमनि वसूनां चिकितुषी प्रथमा यज्ञानाम् अहं सुवे पितरमस्य मूर्धन्ममयो निरप्स्वान्तः समुद्रे य एवं वेद स दैवीं सम्पदमाप्नोति ते देवा अब्रुवन् नमो देव्ये महादेव्ये शिवायै सततं नमः नमः प्रकृत्यै भद्रायै न्यदाः प्रणतास्मताम् तामग्निवर्णां तपसा ज्वलन्तीं वेरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणं प्रपद्यामहे सुरान् नाशयित्र्यै ते नमः देवीं वाचमजयन्त देवास्तां विश्वरूपाः पशवो वदन्ते सा नामन्द्रेषमोर्जन्दुहानाधेनुर्वागस्मानुपशुष्टुते तु कालरात्रिं ब्रह्मस्तुतां वैष्णवीं स्कन्दमातरम् सरस्वतीमदितिं दक्षदुहितरन्नमामः पावनां शिवां महालक्ष्मी च विद्महे सर्वशक्त्यै च धीमहि तन्नो देवी प्रचोदयात् अदितिर्ह्यजनिष्ठदक्षया दुहिता तव तां देवा अन्वजायन्त भद्रा अमृतबन्धवः कामो योनिः कमला वज्रपाणिर्गुहाः सा मातरिश्वाभ्रमिन्द्रः पुनर्गुहा सकला मायया च पुरुचैषा विश्वमातादिविद्यो एषात्मशक्तिः एषा विश्वमोहिनी पाशाङ्कुशधनुर्बाणधरा एषा श्रीमहाविद्या य एवं वेद स शोक्तं तरते नमस्ते अस्तु भगवती मातरस्मान् पाहि सर्पतः सैषाष्टौ वसवः शैशैकादश रुद्राः
सैषा द्वादशादित्याः सैषा विश्वे देवाः सोमपा असोमपाश्च सैषा यातु धाना असुरा रक्षांसि पिशाचा यक्षाः सिद्धाः सैषा षत्वरजस्तमांसि सैषा ब्रह्म विष्णुरुद्ररूपिणी सैषा प्रजापतीन्द्रमनवः सैषा ग्रहनक्षत्रज्योतिंषे कलाकाष्ठादिकालरूपिणी तामहं प्रणौमि नित्यं पापापहारिणीं देवीं भुक्तिमुक्तिप्रदायिनीम् अनन्तां विजयां शुद्धां शरण्यां शिवदां शिवां वियदीकारसंयुक्तं वीतिहोत्रसमन्वितम् अर्धेन्दुलसितं देव्या बीजं सर्वार्थसाधकम् एवमेकाक्षरं ब्रह्मायतयः शुद्धचेतसः ध्यायन्ति परमानन्दमया ज्ञानाम्बुराशयः वाङ्माया ब्रह्मसूस्तस्मात् षष्ठं वक्त्रसमन्वितम् सूर्यो वामश्रोत्रबिन्दुसंयुक्तश्चातृतीयकः नारायणेन सम्मिश्रो वायुश्चाधरयुक्ततः विच्चेन वार्णकोर्णस्यान्महदानन्ददायकः हृत्पुण्डरेकमध्यस्थां प्रातः सूर्यशमप्रभां पाशाङ्कुशधरां सौम्यां वरदाभयहस्तकां त्रिनेत्रां रक्तवसनां भक्तकामदुघां भजे नमामि त्वां महादेवीं महाभयविनाशिनीं महादुर्गप्रशमनीं महाकारुण्यरूपिणीं यस्याः स्वरूपं ब्रह्मादयो न जानन्ति तस्मादुच्यते अज्ञेया यस्या अन्तो न लभ्यते तस्मादुच्यते अनन्ता यस्या लक्ष्यन्नोपलभ्यते तस्मादुच्यते अलक्ष्या यस्या जननन्नोपलभ्यते तस्मादुच्यते अजा एकेव सर्वत्र वर्तते तस्मादुच्यते एका एकेव विश्वरूपिणी तस्मादुच्यते नैका अत एवोच्यते यज्ञेयानन्ता लक्ष्या जैका नैकेते मन्त्राणां मातृका देवे शब्दानां ज्ञानरूपिणी ज्ञानानां चिन्मयातीता शून्यानां शून्यसाक्षिणी यस्याः परतरं नास्ति सैषा दुर्गा प्रकीर्तिता तां दुर्गां दुर्गमां देवीं दुराचारविघातिनीं नमामि भवभीतोऽहं संसाराण्डवतारिणीम् इदमथर्वशीर्षं योधीते स पञ्चाथर्वशीर्षजपफलमाप्नोति इदमथर्वशीर्षमज्ञात्वा योर्चां स्थापयते शतलक्षं प्रजप्त्वामीशोर्चा सिद्धिन्न विन्दते शतमष्टोत्तरं चास्य पुरश्चर्याविधिः स्मृतः दशवारं पठेद् यस्तु सद्यः पापैः प्रमुच्यते महादुर्गाणि तरते महादेव्याः प्रसादतः सायमधीयानो दिवसकृतं पापन्नाशयते प्रातरधीयानो रात्रिकृतं पापन्नाशयते सायं प्रातः प्रयुञ्जानो अपापो भवते निशीथे तुरीयसन्ध्यायां जप्त्वा वाक्सिद्धिर्भवते
नूतनायां प्रतिमायां जप्त्वा देवता सान्निध्यं भवते प्राणप्रतिष्ठायां जप्त्वा प्राणानां प्रतिष्ठा भवते भौमाश्विन्यां महादेवी सन्निधौ जप्त्वा महामृत्युन्तरते स महामृत्युन्तरति य एवं वेद इत्युपनिषदा श्रीदेव्यार्पणमस्तु।